श्रीगुरुभ्यो नमः। हरिः ओम्। सत्यं ज्ञानमनन्तं ब्रह्म शिवादिकृतं जगद्रूपं गोविन्दं तमचिन्त्यं हेतुमदोषं नमस्यामः। सूत्रांशुभिस्तमांसि व्युदस्य वस्तूनि परीक्षयते सजयति सात्यवतेयो हरिरनुरुक्तो न तत्प्रेष्ठः। ओम नास्ति अथातो ब्रह्मजिज्ञासा जन्माद्यस्य यतः शास्त्रयोनित्वात् तत्तु समन्वयात् ईख्यतेर्नाशब्दम् इति वर्तते। पंचममिदं सूत्रम्। अस्मिन् सूत्रे विषयः भवति भगवतः शब्दवाच्यत्वम् अस्ति इति। अवतरणिकायां भाष्यकारैः उक्तं ब्रह्मणः अवाच्यत्वम् अस्मिन् सूत्रे निरस्यते इति। अवाच्यत्वं नाम शब्द अवाच्यत्वं। ब्रह्म वचनवृत्त्या शब्दविषयो न भवति इति यत् वर्तते तन्निरस्यते इति अर्थः। संशयः कथं जातः इत्युक्ते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति तैत्तरीये यद्वाचा अनभ्युदितं येन वागभ्युद्यते तदेव ब्रह्म तद्विद्धि नेदं यदिदमुपासते इति केनोपनिषदि च पठ्यते। तत्र संशयः भवति अशब्दं शब्दवाच्यं वा ब्रह्म इति। अशब्दम् इत्यस्य अवाच्यम् इत्यर्थः। शब्दवाच्यं वा इति द्वितीयः विकल्पः, द्वितीयः प्रकारः। संशये प्रकारद्वयम्। एकः प्रकारः अवाच्यं, प्रथमः प्रकारः उक्तः भाष्यकारेण प्रदर्शितः। द्वितीयः प्रकारः भवति शब्दवाच्यं वा इति। अवगतं वा? शब्द अवाच्यं शब्दवाच्यं वा ब्रह्म इति संशयः। श्रुतिस्वारस्यादशब्दं तत्। या श्रुतिरस्ति यतो वाचो निवर्तन्ते यद्वाचा अनभ्युदितम् इत्यादि श्रुतिस्वारस्यात् ब्रह्म शब्द अवाच्यम् इति पूर्वपक्षः। तत्र किमस्ति वाक्यं? श्रुतिस्वारस्यात् अशब्दं तत् इति वाक्यमस्ति भाष्यकारेण। अशब्दम् इत्यस्य अवाच्यम् इत्यर्थः। अवाच्यं ब्रह्म इति पूर्वपक्षः। अन्यथा स्वप्रकाशता हानात्। ब्रह्म यदि शब्दवाच्यं स्यात् तर्हि तस्य स्वप्रकाशत्व हानिर्भवति। स्वप्रकाश इत्युक्ते कोऽर्थः? स्व अन्य मान अनपेक्ष्य प्रकाशः। स्वेतर प्रकाशरहितः स्वप्रकाशः। इदानीं स्वेतर शब्देन प्रकाशः भवति चेत्, प्रकाशितो भवति चेत् स्वेतर स्वं ब्रह्म स्वेतरः शब्दः तेन प्रकाशितो भवति चेत् स्वप्रकाशत्वं नास्ति इति भवति किल। स्वप्रकाशत्वपरिरक्षणाय ब्रह्मणः शब्द अवाच्यत्वमेव अङ्गीकरणीयम् इति तेषाम् आशयः, पूर्वपक्ष अभिप्रायः। यतो प्राप्य निवर्तन्ते वाचश्च मनसा सह अहञ्चान्ये मे देवास्तस्मै भगवते नमः इति भागवते अस्ति। भागवते प्रथमपादे यतो अप्राप्य निवर्तन्ते इति श्रुति अनुसारि वाक्यं तत्। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इत्यस्यैव अनुसरणं, श्रुत्यनुसरणम् अस्ति। एवञ्च स्मृतिरपि अस्ति, श्रुतिरपि अस्ति ब्रह्मणः अवाच्यत्वविषये। तस्मात् ब्रह्म अवाच्यम् इति पूर्वपक्षः। इत्येवं प्राप्ते ब्रह्म अवाच्यमिति पूर्वपक्षं निराकर्तुम् आह सूत्रकारः किं तत् सूत्रम्? ईक्षतेर्न अशब्दं पदत्रय घटितमिदं सूत्रम्। एकं पदम् ईक्षतेः
द्वितीयं पदं न अशब्दमिति तृतीयं पदम् अस्य सूत्रस्य अर्थः अशब्दमित्यस्य अभिप्रायः नास्ति शब्दः यस्मिन् तत् अशब्दमिति विग्रहः तत्र शब्द इत्यस्य वाचक इत्यर्थः एवञ्च यस्य वाचकं नास्ति वाचकः शब्दः नास्ति तत् अशब्दम् इति अभिप्रायः भवति ईदृशं ब्रह्म न भवति वाचकशब्दरहितं ब्रह्म न भवति ब्रह्म वाचकशब्दरहितं न भवति वाचकरहितं न भवति वाचकरहितं न भवति इति निषेधेन अर्थः कः लभ्यते ब्रह्मवाचकाः शब्दाः सन्ति इत्यर्थः लभ्यन्ते एवञ्च शब्दवाच्यं ब्रह्म इत्यर्थः लभ्यते किल अवगतं वा पश्यतु तत्रैव लिखितमस्ति किन्तु शब्दवाच्यमेव तत् ब्रह्म किं भवति शब्दवाच्यमेव भवति कुतः इत्युक्ते ईक्षतेः इति कारणमुक्तम् ईक्षतेः इत्यस्य अभिप्रायः ज्ञानविषयः इति ज्ञानविषयत्वात् एवञ्च ज्ञानस्य विषयं भवति ब्रह्म शब्दवाच्यमपि भवत्येव तस्मात् इति आशयः सूत्रकाराणाम् अवगतम् एतावत्पर्यन्तम् उत्तरत्र तन्तोपनिषदं पुरुषं पृच्छामि तन्तु औपनिषदं पुरुषं तत् तु तन्तौपनिषदं पुरुषं पृच्छामि इत्यत्र तं तु औपनिषदम् इति औपनिषदम् इति पदमस्ति पृच्छामि इति पृष्ठस्य पुरुषस्य शिष्यस्य औपनिषद समाख्यादर्शनाद् इत्यर्थः पृष्ठस्य पुरुषस्य औपनिषदः समाख्या अपि दृष्टा अस्ति अस्य च अभिप्रायः कः गुरुशिष्ययोर्मध्ये ब्रह्मविषयक विचारः प्रस्तुतः तत्र गुरुः ब्रह्मणः औपनिषदत्वं उपदिशति औपनिषत् समाख्या इत्युक्ते को अर्थः अभिप्रायः कः उपनिषद् अतिरिक्तवेद्यता ब्रह्मणः नास्ति इत्यर्थः उपनिषद्वेद्यता एवञ्च वाच्यत्वम् अभिप्रेतम् उपनिषदः अपि भावे तिप्रत्ययस्तु आर्षः भावार्थे यद्यपि तिप्रत्ययः न भवति किल करणार्थे तिप्रत्ययः भवति परन्तु ईक्षतेः इत्यत्र तिप्रत्ययः श्रूयते कस्मिन् अर्थे भावार्थे तत् कथं संगच्छते व्याकरणरीत्या इत्युक्ते आर्षः इत्यस्य ऋषिप्रणीतः अयं प्रयोगः इत्यभिप्रायः यः प्रयोगः ऋषिप्रणीतो भवति सः व्याकरणशास्त्रेषु अदृष्टोपि अङ्गीकर्तव्यः अवगतं वा एवं सर्वे वेदा यत् पदमामनन्ति इत्यादि वाक्येभ्यश्च ब्रह्मणः शब्दवाच्यत्वम् अस्ति इत्यस्मिन् विषये इमानि वाक्यान्यपि प्रमाणानि भवन्ति सर्वे वेदा यत् पदमामनन्ति इत्यादि वाक्यानि तस्मादपि ब्रह्म शब्दवाच्यम् इति आशयः अशब्दं तु कार्त्स्नेन अशब्दितत्वात् तर्हि उपनिषदि तत्र तत्र अशब्दम् इति श्रूयते किल तस्य अभिप्रायः कः उपनिषदि वेदेषु तत्र तत्र यद्वाचानभ्युदितं यतो वाचो निवर्तन्ते इत्यादि वाक्ये अवाच्यत्वं ब्रह्मणः श्रूयते तस्य आशयः कः
भाष्यकारैः व्याख्यातं कार्स्नेन अशब्दितत्वात् ब्रह्म अशब्दं तावदेव। कार्स्नेन इत्यस्य कृत्स्नस्य भावः कार्स्न्यं, साकल्येन शब्दगोचरं न ब्रह्म इत्येव अर्थः। ब्रह्म विषये सर्वांशतया शब्दैः वक्तुं न शक्यते। तथा दृष्टं किल लोके अपि। पश्यतु इदानीं मेरुः कश्चन पर्वतविशेषः दृष्टोपि कार्स्नेन द्रष्टुं न शक्यते इति अदृष्टः इति कथ्यते। अत्रैव अस्ति सप्तगिरिः। सप्तगिरिदर्शनम् अस्माभिः कार्स्नेन कर्तुं शक्यते वा साकल्येन? पर्वतैकदेशः द्रष्टुं शक्यते तावदेव, एकदेशदर्शनं भवति। परन्तु सप्तगिरिरस्ति, न सर्वांशे दर्शनं। सर्वांशे दर्शनं नास्ति, दर्शनमस्ति एकांशे। तत्र यथा सर्वांशे दर्शनाभावात् अदृश्यः इति कथ्यते मेरुः, तथैव ब्रह्मणः अपि अशब्दत्वं नाम अवाच्यत्वं कार्स्नेन शब्दवाच्यत्वं नास्ति इत्यभिप्रेत्य उच्यते इति आशयः। अवगतं? तावदेव तस्य वाक्यस्य अर्थः। भाष्यवाक्यं किमस्ति पश्यतु। अशब्दन्तु कार्स्नेन अशब्दितत्वात् दृष्टोऽपि मेरुः कार्स्नेन अदर्शनात् अदृष्टः कथ्यते। अन्यथा शब्दवाच्यत्वमेव ब्रह्मणः अत्र निषिध्यते चेत् नास्तेव शब्दवाच्यत्वम् इति अभिप्रायः स्यात्। तर्हि यत इति अप्राप्य इति अनभ्युदितम् इति तदेव ब्रह्म इति व्याकुप्यात्। यत इति वर्तते, यतो वाचो निवर्तन्ते इति श्रुतौ यत इति पदं यत्पदमस्ति। यत्पदेन कः वाच्यः? यत्पदेन किं धर्तव्यं? श्रुतिव्याख्यानावसरे श्रुतिवाक्यमस्ति किल। यदिदं श्रुतिवाक्यं यतो वाचो निवर्तन्ते, तत्र यत्पदस्य अर्थः कः? ब्रह्म किल। तर्हि भवद्भिः किम् उक्तं? येन केनापि शब्दवाच्यता, येन केनापि शब्देन वाच्यता ब्रह्मणा नास्ति इति उक्तं। श्रुतौ शब्दवाच्यत्वमेव नास्ति चेत् ब्रह्मणः यत इति पदेन किं धर्तव्यं? कोपः भवति किल तस्य शब्दस्य। श्रुतिव्याकोपः इत्यर्थः। एवं अप्राप्य इति अनभ्युदितम् इति तदेव ब्रह्म इत्यपि वर्तते श्रुतौ शब्दः। तेषां शब्दानां कोपः संजायेत। तस्मात् अवश्यं ब्रह्मणः शब्दवाच्यत्वम् अङ्गीकरणीयम् इत्यर्थः। स्वात्मना वेदेन ज्ञापनं खलु स्वप्रकाशतया न विरुध्यते। पूर्वपक्षसमये शब्दवाच्यत्व अंगीकारे स्वप्रकाशता हानिः आक्षिप्ता। तस्य उत्तरमिदं वाक्यं। स्वप्रकाशतापि न विरुध्यते इति उत्तरं। कथं? स्व इत्यस्य ब्रह्म इत्यपि अर्थः, स्व इत्यस्य वेदः इत्यपि अर्थः। स्व इत्यस्य कः अर्थः? वेदः। वेदोऽपि स्वात्मभूतः नाम ब्रह्मभूतः। एवञ्च ब्रह्मभूतेन वेदेन ज्ञापनं भवति। तस्मात् स्वप्रकाशता उपपद्यते, न तया विरुध्यते। एवञ्च स्वप्रकाशता विरोधः नास्ति, स्वप्रकाशता हानिर्नास्ति, विरोधः नास्ति, हानिर्नास्ति। यतो हि स्वपदेन वेदः स्वेन वेदेन स्वात्मभूतेन वेदेन प्रकाशतया नाम ज्ञापनं भवति ब्रह्मणः इति स्वप्रकाशतया न विरोधः।
पूर्वं किमुक्तं शब्दवाच्यत्वं यदि अङ्गीक्रियते तर्हि स्वप्रकाशत्वहानिः इति आक्षेपः, परन्तु इदानीं नास्ति। तस्य स्वात्मकत्वं तु उपरि वक्ष्यते। वेदस्य ब्रह्मरूपत्वं कथम् इत्युक्ते उत्तरत्र भाष्यकारैः तस्य अभिप्रायः उच्यते इति उपरि वक्ष्यते इत्यर्थः। तस्मात् शब्दवाच्यं ब्रह्म। एवञ्च अनेन किम् आगतं? ब्रह्मणः अवाच्यत्वं पूर्वपक्षे उक्तं, सिद्धान्तस्तु सूत्रकारैः भाष्यकारैः ब्रह्मवाच्यमिति कृतम्। एवञ्च ब्रह्मशब्दवाच्यम्। अवगतं वा? प्रश्नः अस्ति वा? अलम्